याज्ञवल्क्य उवाच। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोः मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोः मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोः मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोः मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोः मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोः मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यं दिव्यं सौभाग्यदायकं। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यं दिव्यं सौभाग्यदायकं। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यं दिव्यं सौभाग्यदायकं। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यं दिव्यं सौभाग्यदायकं। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं। शरीरारोग्यं दिव्यं सौभाग्यदायकं। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं। ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। शृणुस्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरोहं मे भास्करः पातु ललाटमेडमितदुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धया। सुस्नातो यो जपेत् सम्यग्योधिते स्वस्थः मानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति।